मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अग्रे अकस्वर्णे दीर्घः तदेव सूत्रं खलु। अकस्वर्णे दीर्घः अकः सवर्णे दीर्घः इति त्रिपदात्मकं सूत्रमिदम्। अत्र इको यणचि इति सूत्रेण अचि इति अनुवर्तते। एवं एकः पूर्वपरयोः इति सूत्रस्य अधिकारसूत्रमपि अत्र प्रवर्तते। तथा च सूत्रार्थं वक्ति अकः सवर्णे अचि परे, अकः इति पंचमी विभक्तिः अर्थात् अकः परे इत्यर्थः। अकः सवर्णे अचि परे दीर्घः एकादेशः स्यात् इति सूत्रार्थः सम्पद्यते। अकः सवर्णे अचि परे दीर्घः एकादेशः स्यात्। अस्य उदाहरणं तु भवति दैत्या अरिः। दैत्या इत्यत्र यकारोत्तर अकारः अवर्णः, एवं अरिः इत्यत्रापि अकारः वर्तते, सोऽपि अवर्णः अर्थात् सवर्ण अवर्णः। अकः सवर्णे अज्वर्णः परे वर्तते, अतः किं भवति अत्र दीर्घः भवति, सवर्णदीर्घः भवति इत्यभिप्रायः। अत्र सवर्णदीर्घः नाम अकारस्य दीर्घः इत्युक्ते कः भवति इति प्रश्ने तत्र अकारस्य सवर्णे दीर्घः नाम अकारस्य स्थानं वर्तते कंठस्थानम्, एवं विवृतप्रयत्नं वर्तते। तथा च कंठस्थान विवृतप्रयत्न वर्णः नाम अत्र कः भवति इत्युक्ते आकारः एव आगच्छति। आकारः आगत्य तत्र किं रूपं भवति, दैत्यारिः इति रूपं सिद्ध्यति। एवमेव श्रीशः विष्णुदयः इत्यादावपि तद्वदेव इति चिन्तनीयं भवति। एवं अवगन्तुं शक्यते खलु श्रीशः इत्यादौ अपि भवतु। तर्हि अनन्तरं पृच्छति अचि किम्, अत्र दलकृत्यं चिन्त्यते। अचि किम् इति, अचि किम् अर्थात् अचि परे इति उक्तवन्तः। कुतः? यतः अकः सवर्णे दीर्घः इत्युक्ते तत्र सवर्णे परे इत्येव अलम्, सूत्रे एव वर्तते सवर्णे इति। अकः सवर्णवर्णः नाम कः भवति? अकः सवर्णवर्णः अग्वर्णः एव भवति, अज्वर्णः एव भवति। तथा च किमर्थम् अचि इत्युक्तवन्तः इति प्रश्ने कृते तत्र वक्ति भोः यदि अचि इति न वदामः तर्हि हलिपरे अपि सवर्णदीर्घः स्यादित्यापत्तिः भवति। कुतः इत्युक्ते पश्यतु, कुमारी शेते इत्यस्ति। कुमारी शेते इत्यत्र किं भवति, शेते इति शकारः वर्तते, तस्य स्थानम् इचु यशानां तालु इत्युक्तत्वात् शकारस्य तालुस्थानम्। एवं कुमारी इत्यत्रापि विद्यमानस्य ईकारस्यापि तालुस्थानं वर्तते। तथा च अनयोः सावर्ण्यात् अत्रापि सवर्णदीर्घः स्यात्, कुमारीते इति अनिष्टं संजायेत। तन्माभूदिति उक्तवन्तः इति चेत् अर्थात् प्रश्नः पृच्छति यत्र अचि किम् इत्युक्ते हलिपरे अपि स्यादिति। अयं प्रश्नः अस्य प्रश्नस्य अवकाशः विद्यते वा चिन्तनीयं भवति। कुतः? यदि अचिति न वदामः तर्हि हलिपरे अपि तत्रापि सवर्णदीर्घः स्यादित्यापत्तिः भवति इति बालोऽपि वक्ति। बालोऽपि तादृशविषयम् अधिकृत्य वक्तुं शक्यते बालेनापि। तर्हि किमर्थम् अयं प्रश्नः अत्र पृष्टः वर्तते इति चेत् भोः तत्र पश्यतु, कुमारी शेते इत्यत्र यदि अचि इति न वदामः, केवलम् अकः सवर्णे दीर्घः इति वदामः तर्हि किं स्यात्, अत्र कुमारी शेते इत्यत्र सवर्णदीर्घः स्यात् इत्युक्तवन्तः। कुतः सवर्णदीर्घः इत्युक्ते कुमारी इत्यस्यापि ईकारस्य स्थानं वर्तते तालुस्थानं,
शकारस्यापि तालुस्थानं वर्तते तथा च तालुस्थानसाम्यात् तत्र सावर्ण्यं वर्तते इति कृत्वा दीर्घः भवति खलु इति चेत् भोः पश्यतु तत्र सावर्ण्यमेव नास्ति। कुतः इत्युक्ते पूर्वमेव तस्य निषेधः कृतः वर्तते। कुतः तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रानन्तरं पठितं वर्तते। सूत्रं किं सूत्रं तत् नाज्झलौ इति सूत्रं। तथा च नाज्झलौ इति सूत्रेण तावत् अज्वर्णस्य एवं हल्वर्णस्य च परस्परं सावर्ण्यं नास्ति इति निषेधः कृतः वर्तते। तत्कथम् उच्यते कुमारी शेते इत्यत्रापि दीर्घः स्यात् इति। कुतः अकस्सवर्णे दीर्घः इत्येव अलम्। अकस्सवर्णे दीर्घः इत्युक्ते सवर्णे अच्वर्णे परे इत्येव अर्थः भवति। कुतः हल्वर्णस्य सावर्ण्य अभावात् अचः साकं तत्र हल्वर्णस्य सावर्ण्यं नास्ति। तथा च सावर्ण्य अभावात् तत्र किं तत्र तावत् अयम् आक्षेपः एव न भवति। कुमारी शेते इत्यत्रापि सवर्णदीर्घः स्यादिति। तत्कथम् अचि इति किमर्थं वक्तव्यं तर्हि? अचि इति मास्तु। अचि इति पदस्य अभावेपि कुमारी शेते इत्यत्र दीर्घः न भवति। अतः किमर्थं वक्तव्यम् इति चेत् भोः पश्यतु इदानीं कुमारी शेते इत्यत्र नाज्झलौ इति सूत्रेण ईकारस्य एवं हल्वर्णस्य च सावर्ण्यं नास्ति इत्युक्तवन्तः। परन्तु नाज्झलौ इति सूत्रे तावत् यः निषेधः कृतः सावर्ण्य निषेधः स च निषेधः केवलम् अक्षरसमाम्नायिके विद्यमानानां वर्णानाम् एव कृतः वर्तते निषेधः। तत्र अक्षरसमाम्नाये तावत् कः ऐवुण् ऋळृक् इत्यत्र आ इ उ इत्यत्र ईकारस्यापि तत्र ग्रहणं कृतः वर्तते वा? तस्य ग्रहणं कृतं वा? न कृतं वर्तते। तथा च ईकारस्य तत्र अभावात् केवलम् इकारस्य अर्थात् ह्रस्व इकारस्य एवं हल्वर्णस्य च सावर्ण्यं नास्ति इत्यभिप्रायः। भोः तत्कथम् उच्यते? अ इत्युक्ते 18 प्रभेदानामपि ग्रहणं कर्तव्यं खलु। अयि भोः कुतः कर्तव्यं कस्मात् ज्ञायते इति चेत् ग्रहणकशास्त्रं वर्तते। ग्रहणकशास्त्रं तावत् किं सूत्रं तत् अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रं। तेन सूत्रेण तावत् तत्रापि किं भवति इ इत्युक्ते 18 प्रभेदानां ग्रहणं कर्तव्यम् इति ज्ञायते अनेन सूत्रेण। तथा च सवर्णानां ग्रहणात् ईकारस्य अर्थात् नाज्झलौ इति सूत्रे आकारस्य अज्वर्णस्य नाम ईकारस्य एवं शकारस्य च सावर्ण्यनिषेधः कृतः इति चेत् भोः पश्यतु तत्र एवं वक्तुं न शक्यते। यदि तत्र दीर्घस्यापि एवं दीर्घवर्णानाम् एवं हल्वर्णानां च परस्परं सावर्ण्यनिषेधः तत्र कृतः चेत् तर्हि नाज्झलौ इति सूत्रे तत्र विग्रहवाक्यं कथम् आसीत्? आकारसहितः अच आच आच्च हल् च आज्झलौ इति। तत्र आकारस्य प्रश्लेषः कृतः वर्तते। कुतः प्रश्लेषः कृतः? कुतः इत्युक्ते विश्वपाभिः इत्यत्र ढत्वं नाभूत् इत्येतदर्थं। परन्तु आकारस्य प्रश्लेष अभावेपि अकार इत्युक्ते दीर्घानां प्रभेदानामपि ग्रहणं भवति चेत् कुतः तत्र आकारस्य प्रश्लेषः कृतः? तेन च ज्ञायते तत्र भोः अ इत्युक्ते नाज्झलौ सूत्रे अ इत्युक्ते आकारस्य ग्रहणं न भवति इति। दीर्घादीनां प्रभेदानां ग्रहणं न भवति इति। कुतः भोः इत्युक्ते भोः यदा अणुदित्सवर्णस्य च इति सूत्रं वर्तते, अणुदित्सवर्णस्य च ग्रहणकशास्त्रं वर्तते, तत् सूत्रं सावर्ण्यविधिनिषेधाभ्यां प्राक् तस्य निष्पत्तिः एव नास्ति।
कुतः इत्युक्ते तत्र सूत्रक्रमः एवं वर्तते, नाज्जलौ इति एवं तुल्यास्य प्रयत्नं सवर्णम् इति, अर्थात् तुल्यास्य प्रयत्नं सवर्णम् अनन्तरं नाज्जलौ इति, अनन्तरं सूत्राणाम् अनन्तरं तदा किं भवति, अणुदित्सवर्णस्य च इति। तथा च नाज्जलौ इति सूत्रप्रवृत्तिकाले अर्थात् तुल्यास्य सावर्ण्यविधायकसूत्रस्य प्रवृत्तिकाले वा तन्निषेधसूत्रस्य प्रवृत्तिकाले वा अस्य निष्पत्तिः एव नास्ति। अर्थात् अणुदित्सवर्णस्य च इति सूत्रस्य स्वरूपम् एव नास्ति तदा। तथा च नाज्जलौ इति सूत्रप्रवृत्तिकाले अच नाम 18 प्रभेदानां ग्रहणं कर्तव्यम् इति नास्ति तत्र नियमः। तथा च तस्मिन् काले नास्ति तादृशनियमः इति कारणात् ईकारस्य एवं शकारस्य च अर्थात् दीर्घस्य ईकारस्य एवं शकारस्य च किं भवति, सावर्ण्यं भवत्येव, सावर्ण्यं वर्तते एव। अतः सावर्ण्यसत्वात् अत्रापि किं स्यात्, भोः दीर्घः स्यात् इत्यापत्तिः भवति। एवञ्च अकस्सवर्णे दीर्घः इति केवलं यदि उच्यते तर्हि सवर्णे परे इत्युक्ते सवर्णवर्णः नाम शकारः अपि भवति इति कृत्वा तस्यापि दीर्घः स्यात् इत्यापत्तिः। अतः किम् उक्तवन्तः, अचि इति उक्तवन्तः। अचि इति यदि वदामः तर्हि सूत्रार्थः अकः सवर्णे अचि परे दीर्घः न तु हलि परे। एवञ्च शकारः नाम हल्वर्णः वर्तते, अतः तत्र दीर्घः न भवति इत्येतदर्थम् इको यणचि सूत्रेण अचि इत्यनुवर्तते इत्यभिप्रायः। तत्र एवं अकः इति किम् इति पृच्छति प्रश्नोत्तरम्। अकः इति किमर्थं वदति भवान् इति चेत् तत्र किं भवति, हरे ये इति भवति। चतुर्थी विभक्तौ तावत् हरे ये इति ङे इति प्रत्यये ये इति भवति। तत्र हरे ये इत्यवस्थायां तत्रापि किं स्यात्, यदि अकः इति न वदामः तर्हि किं स्यात्, अज्वर्णे इत्युक्ते तर्हि एकारस्य एकारे परे तत्र दीर्घः नाम एकारः एव स्यात्, तन्मा भूत्। तथा च हरे ये इत्यवस्थायां हरे इत्येव रूपं स्यात्, तन्मा भूत् इत्येतदर्थं किमुक्तम्, अकः इति। अकः इत्युक्ते अक्वर्णे तावत् एकारः नान्तर्भवति, अतः तत्र सवर्णदीर्घः न भवति, अपि तु एचोयवायावः इति सूत्रेण अयादेशः आगत्य हरय ये हरये इति रूपं सिद्ध्यति इत्यभिप्रायः। एवम् अवगतं वा? एवम् अनन्तरम् अत्र भट्टोजिदीक्षितमहोदयः किञ्चित् विशेषं वक्ति, कञ्चन विशेषं वक्ति सः। भोः यद्यपि तस्य मनसि एवं वर्तते, भोः यद्यपि अकोकि दीर्घः इत्येव सुवचम् इति वक्ति। अकोकि दीर्घः इत्येव सुवचम् अर्थात् अकः अकिपरे दीर्घः, एवं सूत्रस्य अकस्सवर्णे दीर्घः इति सः उक्तवान् महर्षिः। परन्तु गौरवं भवति तत्सूत्रं, गुरुभूतं वर्तते। एवं वक्तुं शक्यते अकोकि दीर्घः इति। अकः अकिपरे, तत्र अकः अकिपरे नाम यथासङ्ख्यमनुदेशसमानम् इति सूत्रेण यथासङ्ख्यमेव भवति। तथा च अकः अकिपरे दीर्घः इत्येव वक्तुं शक्यते, अथापि महर्षिः एवम् उक्तवान् किमर्थम् इति। अतः मम तु एवं भाति इति सः वक्ति। अकोकि दीर्घः इत्येव सुवचम् इति सः वक्ति। परन्तु यदा तस्य भट्टोजिमहोदयः यदा पाणिनिमहर्षेः उपरि गौरवं भवति, आदरं भवति, तदा तत् समीचीनम् इति यथा कथमपि वर्णयति। यदा तस्य मनसि गौरवं न भवति तदा एवं वदति वा इति भाति। एवमेव सः तस्य मनसि किं वर्तते इति ज्ञातुं न शक्नुमः। एवं भवतु नाम अकोकि दीर्घः इत्येव सुवचम् इति वक्ति सः। एवं ऋतिसवर्णे रुवा, ऋकारस्य सवर्णे ऋकारे परे ऋकारः आदेशः भवति इत्यर्थः। होतृकारः इति ऋतिसवर्णे लृव,
तत्र दीर्घः नास्ति लृकारस्य, अतः लृकारः एव आगच्छति। होतृ लृकारः होतृलृकारः इति रूपं भवति। पक्षे ऋकारः सावर्ण्यात् अर्थात् ऋतिसवर्णेरुवा इत्यत्र ऋकारस्य ऋकारे परे यद्यपि अकसवर्णे दीर्घः इति दीर्घः आगच्छति, परन्तु तस्य अपवादः ये अयं वार्तिकः वर्तते। ऋतिसवर्णे ऋ ह्रस्वऋकारः एव भवति इति, तथा च होतृकारः होतृकारः इत्येव भवति। विकल्प इत्युक्तत्वात् वा इत्युक्तत्वात् तत्र किं भवति, ऋकारः दीर्घः अकसवर्णे दीर्घः इति दीर्घः अपि भवति, होतृकारः इति रूपं भवति। एवं ऋतिसवर्णे ऋवा इति, तत्र दीर्घः अपि वा इत्युक्तत्वात् ऋकारः यदि भवति तर्हि होतृलृकारः, यदि लृकारः न भवति आदेशः तदा लृकारस्य दीर्घः नाम ऋवर्णयोः मितः सावर्ण्यम् इत्युक्तत्वात् ऋकारः एव दीर्घः आगच्छति, होतृकारः इति रूपं सिद्ध्यति। अनन्तरं ऋति ऋवा लृति लृवा इति उभयत्रापि विधेयं वर्णद्वयं द्विमात्रम्। अत्र विशेषः वर्तते, मास्तु अद्यालं अद्य एतावदलं, श्वः कुर्मः, श्वः समापयामः। श्वः समापयितुं शक्यते, अत्सन्धिः भवतु अद्यालं तर्हि। व्यासाय भवनाशाय